अथ दशमोऽध्यायः। श्रीशुक उवाच। श्रीशुक उवाच। श्रीशुक उवाच। अत्र सर्गो विसर्गश्च। अत्र सर्गो विसर्गश्च। अत्र सर्गो विसर्गश्च। स्थानं पोषणमूतयः। स्थानं पोषणमूतयः। स्थानं पोषणमूतयः। मन्वन्तरेशानुकथा। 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 निरोधो मुक्तिराश्रयः। निरोधो मुक्तिराश्रयः। निरोधो मुक्तिराश्रयः। दशमस्य विशुद्ध्यर्थम्। दशमस्य विशुद्ध्यर्थम्। दशमस्य विशुद्ध्यर्थम्। नवानामिह लक्षणम्। नवानामिह लक्षणम्। नवानामिह लक्षणम्। वर्णयन्ति महात्मानः। वर्णयन्ति महात्मानः। वर्णयन्ति महात्मानः। श्रुतेनार्तेन चाञ्जसा। श्रुतेनार्तेन चाञ्जसा। श्रुतेनार्तेन चाञ्जसा। भूतमात्रेन्द्रियधियाम्। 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 जन्मसर्ग उदाहृतः। जन्मसर्ग उदाहृतः। जन्मसर्ग उदाहृतः। ब्रह्मणो गुणवैषम्यात्। ब्रह्मणो गुणवैषम्यात्। ब्रह्मणो गुणवैषम्यात्। विसर्गः पौरुषस्मृतः। विसर्गः पौरुषस्मृतः। विसर्गः पौरुषस्मृतः। स्थितिर्वैकुण्ठविजयः। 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 पोषणं तदनुग्रहः। पोषणं तदनुग्रहः। पोषणं तदनुग्रहः। मन्वन्तराणि सद्धर्म। मन्वन्तराणि सद्धर्म। मन्वन्तराणि सद्धर्म। ऊतयः कर्मवासनाः। ऊतयः कर्मवासनाः। ऊतयः कर्मवासनाः। अवतारानुचरितम्। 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 हरेश्चास्यानुवर्तिनाम्। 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 सताम् ईशकथाः प्रोक्ता। सताम् ईशकथाः प्रोक्ता। सताम् ईशकथाः प्रोक्ता। नानाख्यानोपबृंहिताः। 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 निरोधोऽस्यानुशयनम्। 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 आत्मनः सह शक्तिभिः। आत्मनः सह शक्तिभिः। आत्मनः सह शक्तिभिः। मुक्तिर्हित्वान्यतारूपम्। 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 स्वरूपेण व्यवस्थितिः। स्वरूपेण व्यवस्थितिः। स्वरूपेण व्यवस्थितिः। आभासश्च निरोधश्च। आभासश्च निरोधश्च। आभासश्च निरोधश्च। यतश्चाध्यवसीयते। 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 साश्रयः परं ब्रह्म। साश्रयः परं ब्रह्म। साश्रयः परं ब्रह्म। परमात्मेति शब्द्यते। परमात्मेति शब्द्यते। परमात्मेति शब्द्यते। योऽध्यात्मिकोऽयं पुरुषः। योऽध्यात्मिकोऽयं पुरुषः। योऽध्यात्मिकोऽयं पुरुषः। सोऽसौ एवादिदैविकः। सोऽसौ एवादिदैविकः। सोऽसौ एवादिदैविकः। यस्तत्रोभयविच्छेदः। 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 पुरुषो ह्याधिभौतिकः। पुरुषो ह्याधिभौतिकः। पुरुषो ह्याधिभौतिकः। एकम् एकतराभावे। एकम् एकतराभावे। एकम् एकतराभावे। यदा नोपलभामहे। यदा नोपलभामहे। यदा नोपलभामहे। त्रितयं तत्र यो वेद। त्रितयं तत्र यो वेद। त्रितयं तत्र यो वेद। सात्मा स्वाश्रयाश्रयः। सात्मा स्वाश्रयाश्रयः। सात्मा स्वाश्रयाश्रयः। पुरुषोण्डं विनिर्विद्य। पुरुषोण्डं विनिर्विद्य। पुरुषोण्डं विनिर्विद्य। यदासौ स विनिर्गतः। यदासौ स विनिर्गतः। यदासौ स विनिर्गतः। आत्मनोयनम् अन्विच्छन्। आत्मनोयनम् अन्विच्छन्। आत्मनोयनम् अन्विच्छन्। अपोस्राक्षीत् शुचिः शुचिः। अपोस्राक्षीत् शुचिः शुचिः। अपोस्राक्षीत् शुचिः शुचिः। तास्ववात्सीत् स्वसृष्टासु। तास्ववात्सीत् स्वसृष्टासु। तास्ववात्सीत् स्वसृष्टासु। सहस्रपरिवत्सरान्। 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 तेन नारायणो नाम। तेन नारायणो नाम। तेन नारायणो नाम। यदापः पुरुषोद्भवाः। यदापः पुरुषोद्भवाः। यदापः पुरुषोद्भवाः। द्रव्यं कर्म च कालश्च। द्रव्यं कर्म च कालश्च। द्रव्यं कर्म च कालश्च। स्वभावो जीव एव च। स्वभावो जीव एव च। स्वभावो जीव एव च। यदनुग्रहतः सन्ति। यदनुग्रहतः सन्ति। यदनुग्रहतः सन्ति। न सन्ति यदुपेक्षया। न सन्ति यदुपेक्षया। न सन्ति यदुपेक्षया। एको नानात्वम् अन्विच्छन्। एको नानात्वम् अन्विच्छन्। एको नानात्वम् अन्विच्छन्। योगतल्पात् समुत्थितः। योगतल्पात् समुत्थितः। योगतल्पात् समुत्थितः। वीर्यं हिरण्मयं देवो। वीर्यं हिरण्मयं देवो। वीर्यं हिरण्मयं देवो। मायया व्यसृजत्रिधा। मायया व्यसृजत्रिधा। मायया व्यसृजत्रिधा। अधिदैवम् अथाध्यात्मम्। अधिदैवम् अथाध्यात्मम्। अधिदैवम् अथाध्यात्मम्। अधिभूतम् इति प्रभुः। अधिभूतम् इति प्रभुः। अधिभूतम् इति प्रभुः। यतैकं पौरुषं वीर्यम्। यतैकं पौरुषं वीर्यम्। यतैकं पौरुषं वीर्यम्। त्रिधा विद्यत तच्छृणु। त्रिधा विद्यत तच्छृणु। त्रिधा विद्यत तच्छृणु। अन्तःशरीराकाशात्। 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 पुरुषस्य विचेष्टतः। पुरुषस्य विचेष्टतः। पुरुषस्य विचेष्टतः। ओजः सहो बलं जज्ञे। ओजः सहो बलं जज्ञे। ओजः सहो बलं जज्ञे। ततः प्राणो महान्नसुः। ततः प्राणो महान्नसुः। ततः प्राणो महान्नसुः। अनुप्राणन्ति यं प्राणाः। अनुप्राणन्ति यं प्राणाः। अनुप्राणन्ति यं प्राणाः। प्राणन्तं सर्वजन्तुषु। प्राणन्तं सर्वजन्तुषु। प्राणन्तं सर्वजन्तुषु। अपानन्तम् अपानन्ति। अपानन्तम् अपानन्ति। अपानन्तम् अपानन्ति। नरदेवमिवानुगाः। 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 प्राणेन क्षिपता क्षुत्रिड्। प्राणेन क्षिपता क्षुत्रिड्। प्राणेन क्षिपता क्षुत्रिड्। अन्तरा जायते प्रभोः। अन्तरा जायते प्रभोः। अन्तरा जायते प्रभोः पिपासतो जक्षतश्च पिपासतो जक्षतश्च पिपासतो जक्षतश्च। प्राङ्मुखं निरभिद्यत प्राङ्मुखं निरभिद्यत प्राङ्मुखं निरभिद्यत। मुखतस्तालु निर्भिन्नं मुखतस्तालु निर्भिन्नं मुखतस्तालु निर्भिन्नं। जिह्वा तत्रोपजायते जिह्वा तत्रोपजायते जिह्वा तत्रोपजायते। ततो नानारसो जज्ञे ततो नानारसो जज्ञे ततो नानारसो जज्ञे। जिह्वया योऽधिगम्यते जिह्वया योऽधिगम्यते जिह्वया योऽधिगम्यते। विवक्षोः मुखतो भूम्नो विवक्षोः मुखतो भूम्नो विवक्षोः मुखतो भूम्नो। वह्निर्वाग्व्याहृतं तयोः वह्निर्वाग्व्याहृतं तयोः वह्निर्वाग्व्याहृतं तयोः। जले वै तस्य सुचिरं जले वै तस्य सुचिरं जले वै तस्य सुचिरं। निरोधः समजायत निरोधः समजायत निरोधः समजायत। नासिके निरभिद्येताम् नासिके निरभिद्येताम् नासिके निरभिद्येताम्। दोधूयति नभस्वती दोधूयति नभस्वती दोधूयति नभस्वती। तत्र वायुर्गन्धवहो तत्र वायुर्गन्धवहो तत्र वायुर्गन्धवहो। घ्राणो नसि जिगृक्षतः घ्राणो नसि जिगृक्षतः घ्राणो नसि जिगृक्षतः। यदात्मनि निरालोकम् यदात्मनि निरालोकम् यदात्मनि निरालोकम्। आत्मानं च दिदृक्षतः आत्मानं च दिदृक्षतः आत्मानं च दिदृक्षतः। निर्भिन्ने ह्यक्षिणी तस्य निर्भिन्ने ह्यक्षिणी तस्य निर्भिन्ने ह्यक्षिणी तस्य। ज्योतिश्चक्षुर्गुणग्रहः ज्योतिश्चक्षुर्गुणग्रहः ज्योतिश्चक्षुर्गुणग्रहः। बोध्यमानस्य ऋषिभिः बोध्यमानस्य ऋषिभिः बोध्यमानस्य ऋषिभिः। आत्मनः तज्जिगृक्षतः आत्मनः तज्जिगृक्षतः आत्मनः तज्जिगृक्षतः। कर्णौ च निरभिद्येताम् कर्णौ च निरभिद्येताम् कर्णौ च निरभिद्येताम्। दिशश्रोत्रं गुणग्रहः दिशश्रोत्रं गुणग्रहः दिशश्रोत्रं गुणग्रहः। वस्तुनो मृदुकाठिन्य वस्तुनो मृदुकाठिन्य वस्तुनो मृदुकाठिन्य। लघु गुर्वोष्णशीतताम् लघु गुर्वोष्णशीतताम् लघु गुर्वोष्णशीतताम्। जिगृक्षतः त्वं निर्भिन्ना जिगृक्षतः त्वं निर्भिन्ना जिगृक्षतः त्वं निर्भिन्ना। तस्यां रोममहीरुहाः तस्यां रोममहीरुहाः तस्यां रोममहीरुहाः। तत्र चान्तर्बहिर्वातः तत्र चान्तर्बहिर्वातः तत्र चान्तर्बहिर्वातः। त्वचालब्धगुणो वृतः त्वचालब्धगुणो वृतः त्वचालब्धगुणो वृतः। हस्तौ रुरुहतुस्तस्य हस्तौ रुरुहतुस्तस्य हस्तौ रुरुहतुस्तस्य। नानाकर्म चिकीर्षया नानाकर्म चिकीर्षया नानाकर्म चिकीर्षया। तयोस्तु बलमिन्द्रश्च तयोस्तु बलमिन्द्रश्च तयोस्तु बलमिन्द्रश्च। आदानम् उभयाश्रयम् आदानम् उभयाश्रयम् आदानम् उभयाश्रयम्। गतिम् जिगीषतः पादौ गतिम् जिगीषतः पादौ गतिम् जिगीषतः पादौ रुरुहादेभिकामिकाम् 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 पद्भ्याम् यज्ञः स्वयं हव्यम् पद्भ्याम् यज्ञः स्वयं हव्यम् पद्भ्याम् यज्ञः स्वयं हव्यम् कर्मभिः क्रियते नृभिः कर्मभिः क्रियते नृभिः कर्मभिः क्रियते नृभिः निरभिद्यत सिष्णो वै निरभिद्यत सिष्णो वै निरभिद्यत सिष्णो वै प्रजानन्दामृतार्तिनः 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 उपस्थ आसीत् कामानाम् उपस्थ आसीत् कामानाम् उपस्थ आसीत् कामानाम् प्रियम् तदुभयाश्रयम् प्रियम् तदुभयाश्रयम् प्रियम् तदुभयाश्रयम् उत्सिसृक्षोः धातुमलम् उत्सिसृक्षोः धातुमलम् उत्सिसृक्षोः धातुमलम् निरभिद्यत वैकुदम् निरभिद्यत वैकुदम् निरभिद्यत वैकुदम् ततः पायुस्ततो मित्र ततः पायुस्ततो मित्र ततः पायुस्ततो मित्र उत्सर्ग उभयाश्रयः उत्सर्ग उभयाश्रयः उत्सर्ग उभयाश्रयः आसिसृप्सोः पुरः पुर्या आसिसृप्सोः पुरः पुर्या आसिसृप्सोः पुरः पुर्या नाभिद्वारमपानतः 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 तत्रापानस्ततो मृत्युः तत्रापानस्ततो मृत्युः तत्रापानस्ततो मृत्युः पृथक्त्वम् उभयाश्रयम् पृथक्त्वम् उभयाश्रयम् पृथक्त्वम् उभयाश्रयम् आदित्सोरन्नपानानाम् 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 आसन् कुक्ष्यन्त्रनाडयः आसन् कुक्ष्यन्त्रनाडयः आसन् कुक्ष्यन्त्रनाडयः नद्यः समुद्राश्च तयोः नद्यः समुद्राश्च तयोः नद्यः समुद्राश्च तयोः तुष्टिः पुष्टिस्तदाश्रये तुष्टिः पुष्टिस्तदाश्रये तुष्टिः पुष्टिस्तदाश्रये निदिध्यासोरात्ममायाम् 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 हृदयम् निरभिद्यत हृदयम् निरभिद्यत हृदयम् निरभिद्यत ततो मनस्ततश्चन्द्रः ततो मनस्ततश्चन्द्रः ततो मनस्ततश्चन्द्रः सङ्कल्पः काम एव च सङ्कल्पः काम एव च सङ्कल्पः काम एव च त्वक्चर्ममांसरुधिर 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 मेदो मज्जास्ति धातवः मेदो मज्जास्ति धातवः मेदो मज्जास्ति धातवः भूम्यप्तेजोमयाः सप्त भूम्यप्तेजोमयाः सप्त भूम्यप्तेजोमयाः सप्त प्राणो व्योमाम्बुवायुभिः प्राणो व्योमाम्बुवायुभिः प्राणो व्योमाम्बुवायुभिः गुणात्मकानीन्द्रियाणि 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 भूतादिप्रभवा गुणाः भूतादिप्रभवा गुणाः भूतादिप्रभवा गुणाः मनः सर्वविकारात्मा मनः सर्वविकारात्मा मनः सर्वविकारात्मा बुद्धिः विज्ञानरूपिणी बुद्धिः विज्ञानरूपिणी बुद्धिः विज्ञानरूपिणी एतद्भगवतो रूपम् एतद्भगवतो रूपम् एतद्भगवतो रूपम्। स्थूलं ते व्याहृतं मया स्थूलं ते व्याहृतं मया स्थूलं ते व्याहृतं मया मह्यादिभिश्चावरणैः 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 अष्टभिः बहिरावृतम् अष्टभिः बहिरावृतम् अष्टभिः बहिरावृतम् अतः परं सूक्ष्मतमम् अतः परं सूक्ष्मतमम् अतः परं सूक्ष्मतमम् अव्यक्तं निर्विशेषणम् अव्यक्तं निर्विशेषणम् अव्यक्तं निर्विशेषणम् अनादिमध्यनिधनम् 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 नित्यं वाङ्मनसः परम् नित्यं वाङ्मनसः परम् नित्यं वाङ्मनसः परम् अमुनि भगवद्रूपे अमुनि भगवद्रूपे अमुनि भगवद्रूपे मया ते अनुवर्णिते मया ते अनुवर्णिते मया ते अनुवर्णिते उभे अपि न गृह्णन्ति उभे अपि न गृह्णन्ति उभे अपि न गृह्णन्ति माया सृष्टे विपश्चितः माया सृष्टे विपश्चितः माया सृष्टे विपश्चितः स वाच्यवाचकतया स वाच्यवाचकतया स वाच्यवाचकतया भगवान् ब्रह्मरूपधृक् भगवान् ब्रह्मरूपधृक् भगवान् ब्रह्मरूपधृक् नामरूपक्रिया धत्ते नामरूपक्रिया धत्ते नामरूपक्रिया धत्ते सकर्मा कर्मकः परः सकर्मा कर्मकः परः सकर्मा कर्मकः परः प्रजापतीन् मनून् देवान् प्रजापतीन् मनून् देवान् प्रजापतीन् मनून् देवान् ऋषीन् पितृगणान् पृथक् ऋषीन् पितृगणान् पृथक् ऋषीन् पितृगणान् पृथक् सिद्धचारणगन्धर्वान् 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 विद्याध्रासुरगुह्यकान् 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 किन्नराप्सरसो नागान् किन्नराप्सरसो नागान् किन्नराप्सरसो नागान् सर्पान् किं पुरुषोरगान् सर्पान् किं पुरुषोरगान् सर्पान् किं पुरुषोरगान् मातृरक्षः पिशाचांश्च मातृरक्षः पिशाचांश्च मातृरक्षः पिशाचांश्च प्रेतभूतविनायकान् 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 कूष्माण्डोन्मादवेतालान् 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 यातु धानान् ग्रहानपि यातु धानान् ग्रहानपि यातु धानान् ग्रहानपि खगान् मृगान् पशून् वृक्षान् खगान् मृगान् पशून् वृक्षान् खगान् मृगान् पशून् वृक्षान् गिरीन् नृपसरीसृपान् गिरीन् नृपसरीसृपान् गिरीन् नृपसरीसृपान् द्विविधाश्चतुर्विधा येऽन्ये द्विविधाश्चतुर्विधा येऽन्ये द्विविधाश्चतुर्विधा येऽन्ये जलस्थलनभौकसः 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 कुशला कुशला मिश्राः कुशला कुशला मिश्राः कुशला कुशला मिश्राः कर्मणाम् गतयस्त्विमाः कर्मणाम् गतयस्त्विमाः कर्मणाम् गतयस्त्विमाः सत्त्वम् रजस्तम इति सत्त्वम् रजस्तम इति सत्त्वम् रजस्तम इति तिस्रः सुरनृनारकाः तिस्रः सुरनृनारकाः तिस्रः सुरनृनारकाः तत्राप्यैकैकशो राजन् तत्राप्यैकैकशो राजन् तत्राप्यैकैकशो राजन् भिद्यन्ते गतयस्त्रिधा। भिद्यन्ते गतयस्त्रिधा भिद्यन्ते गतयस्त्रिधा। यदैकैकतरोऽन्याभ्याम् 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 स्वभाव उपहन्यते स्वभाव उपहन्यते स्वभाव उपहन्यते। स एवेदं जगद्धाता स एवेदं जगद्धाता स एवेदं जगद्धाता। भगवान् धर्मरूपधृक् भगवान् धर्मरूपधृक् भगवान् धर्मरूपधृक्। पुष्णाति स्थापयन् विश्वम् पुष्णाति स्थापयन् विश्वम् पुष्णाति स्थापयन् विश्वम्। तिर्यं नरसुरात्मभिः तिर्यं नरसुरात्मभिः तिर्यं नरसुरात्मभिः। ततः कालाग्निरुद्रात्मा ततः कालाग्निरुद्रात्मा ततः कालाग्निरुद्रात्मा। यत्सृष्टम् इदमात्मनः यत्सृष्टम् इदमात्मनः यत्सृष्टम् इदमात्मनः। सन्नियच्छति कालेन सन्नियच्छति कालेन सन्नियच्छति कालेन। घनानीकमिवानिलः घनानीकमिवानिलः घनानीकमिवानिलः। इत्थं भावेन कथितो इत्थं भावेन कथितो इत्थं भावेन कथितो। भगवान् भगवत्तमः भगवान् भगवत्तमः भगवान् भगवत्तमः। नेत्तं भावेन हि परम् नेत्तं भावेन हि परम् नेत्तं भावेन हि परम्। द्रष्टुमर्हन्ति सूरयः द्रष्टुमर्हन्ति सूरयः द्रष्टुमर्हन्ति सूरयः। नास्य कर्मणि जन्मादौ नास्य कर्मणि जन्मादौ नास्य कर्मणि जन्मादौ। परस्यानुविधीयते परस्यानुविधीयते परस्यानुविधीयते। कर्तृत्वप्रतिषेधार्थम् कर्तृत्वप्रतिषेधार्थम् कर्तृत्वप्रतिषेधार्थम्। माययारोपितम् हि तत् माययारोपितम् हि तत् माययारोपितम् हि तत्। अयं तु ब्रह्मणः कल्पः अयं तु ब्रह्मणः कल्पः अयं तु ब्रह्मणः कल्पः। सविकल्प उदाहृतः सविकल्प उदाहृतः सविकल्प उदाहृतः। विधिः साधारणो यत्र विधिः साधारणो यत्र विधिः साधारणो यत्र। सर्गाः प्राकृतवैकृताः सर्गाः प्राकृतवैकृताः सर्गाः प्राकृतवैकृताः। परिमाणं च कालस्य परिमाणं च कालस्य परिमाणं च कालस्य। कल्पलक्षणविग्रहम् कल्पलक्षणविग्रहम् कल्पलक्षणविग्रहम्। यथा पुरस्ताद्व्याख्यास्ये यथा पुरस्ताद्व्याख्यास्ये यथा पुरस्ताद्व्याख्यास्ये। पाद्मं कल्पम् अथो शृणु पाद्मं कल्पम् अथो शृणु पाद्मं कल्पम् अथो शृणु। शौनक उवाच शौनक उवाच शौनक उवाच। यदाहनो भवान् सूत यदाहनो भवान् सूत यदाहनो भवान् सूत। क्षत्रा भागवतोत्तमः क्षत्रा भागवतोत्तमः क्षत्रा भागवतोत्तमः। चचार तीर्थानि भुवः चचार तीर्थानि भुवः चचार तीर्थानि भुवः। त्यक्त्वा बन्धून् सुदुस्त्यजान् त्यक्त्वा बन्धून् सुदुस्त्यजान् त्यक्त्वा बन्धून् सुदुस्त्यजान्। कुत्र कौशारवेस्तस्य कुत्र कौशारवेस्तस्य कुत्र कौशारवेस्तस्य। संवादोऽध्यात्मसंश्रितः संवादोऽध्यात्मसंश्रितः संवादोऽध्यात्मसंश्रितः। यद्वा स भगवांस्तस्मै यद्वा स भगवांस्तस्मै यद्वा स भगवांस्तस्मै। पृष्टः तत्त्वम् उवाचः। पृष्टः तत्त्वम् उवाचः। पृष्टः तत्त्वम् उवाचः। ब्रूहिनस्तदिदं सौम्य। ब्रूहिनस्तदिदं सौम्य। ब्रूहिनस्तदिदं सौम्य। विदुरस्य विचेष्टितम्। विदुरस्य विचेष्टितम्। विदुरस्य विचेष्टितम्। बन्धुत्यागनिमित्तम् च। बन्धुत्यागनिमित्तम् च। बन्धुत्यागनिमित्तम् च। तथैवागतवान् पुनः। तथैवागतवान् पुनः। तथैवागतवान् पुनः। सूत उवाच। सूत उवाच। सूत उवाच। राज्ञा परीक्षिता पृष्टो। राज्ञा परीक्षिता पृष्टो। राज्ञा परीक्षिता पृष्टो। यदवोचन्महामुनिः। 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 तद्वोऽभिदास्ये शृणुत। तद्वोऽभिदास्ये शृणुत। तद्वोऽभिदास्ये शृणुत। राज्ञः प्रश्नानुसारतः। राज्ञः प्रश्नानुसारतः। राज्ञः प्रश्नानुसारतः। इति श्रीमद्भागवते महापुराणे वैयासिक्याम् 18 सहस्र्याम् पारमहंस्याम् संहितायाम् द्वितीयस्कन्धे दशमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणम् गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।